श्रीमजिनेन्द्रमभिवन्द्यजगत्र एषं साद्वादनायकमनन्तचतुष्टयार्यं श्रीमूलसङ्गसुदृशां सुकृतैकहेतु जैनेन्द्रयज्ञरेषमयभ्यधाय स्वाहा स्नपनप्रस्तावनाय पुष्पां जनी क्षिपेत् सुगन्ध्यसंकृतमदुकृतजस्कृतेन सवर्ण्यमानमिम मान गमणिमानो आरो क्तनवाङ्गेषु चन्दनानुलेपनं करोमि स्वाहा श्रीमण्मन्दरसुन्दरेषु चिजले दते सदार्पाक्षते पीटे मुक्तिवरं निधाय रचितम् तत्पादपद्मस्रजा इन्द्रोऽहं निजभूषणात्मकमिदं यज्ञोपवीतं ददे मुद्राकङ्कणसेकराण्यपि तथा जन्माभिषेकोत्सवे सर्वोपद्यहारिणि सर्वजनमनोरञ्जिनी परिधानोत्तर्यधारिणि हं हं झं झं वं मं सं तं तं पं पं परिधानोत्तर्यं धारयामि स्वाहा परमशान्ताय शान्तिकराय पवित्रीकृताय अहं रत्नोत्रयस्वरूपं यज्ञोपवितं धारयामि मम गात्रं पवित्रं भवतु ह्रीं नमः स्वाहा ॐ सम्यक् दर्शनाय नमः मुद्रिकाधारणं करोमि स्वाहा ॐ सम्यक् ज्ञानाय नमः कङ्कणवन्दनं करोमि स्वाहा ॐ सम्यक् चारित्राय नमः शेखरं धारयामि स्वाहा सन्ति केचिदिह दिव्यकुलप्रसूता दिव्यकुल प्रभूत बलदर्पयुता भो शुद्धिं करोमि स्वाहा ॐ रीं अर्हं ष्वं ठः थह ठः श्रीपीठस्थापयामि स्वाहा क्षीर्णाण्णवशपयसां प्रवाहे प्रक्षा नमो अर्हते भगवते श्रीमते पवित्रतरजनेन श्रीपीठप्रक्षालनं करोमि स्वाहा ॐ प्रीं सम्यग्दर्शन ज्ञानचारित्राय नमः श्रीपीठपूजनं करोमि स्वाहा दुरन्तमोहसन्तानकान्तारदनक्षमम् दर्भे प्रज्वालयामि ज्वालापल्लविताम्बरम् ॐ अग्निप्रज्वालयामि निर्मलाय स्वाहा ॐ म्रीं वन्निकुमाराय स्वाहा ॐ स्वाहा ॐ ह्रीं श्रीं क्षीं भू नागेभ्यः स्वाहा भोक्षेत्रपालजिन प्रप्रतिमाङ्कभाल दृष्टाङ्करालजिनशासनरक्षपाल तैलादिजन्मगुडचन्दनपुष्पधूपै भोगं प्रतीक्ष जगदीश्वरयज्ञकाले विमलसलिलधारा मोदगन्दाक्षतोघे प्रसवकुल वेद्धे दीपधूपे फलो घे पटः पटुतरोघे वस्त्रसदभूषणोघे जिनपतिपदभक्त्या ब्रह्मणं प्राचयामि ॐ क्रोम क्रोम्रीं अत्रस्त विजयभद्र वीरभद्र मणिभद्र भद्र अपराजितपञ्चक्षेत्रपालाः आगच्छ आगच्छतिष्ठनिहितो भव भव षट् इदं जलं गन्धम् अक्षतं पुष्पं नैवेद्यं दीपं धूपं फलं बलिम् स्वस्तिकं यज्ञभागञ्च यजामहे यजामहे अर्घ्यं गृणीन्दं गृणीन्दं स्वाहा अक्षत जलचन्दनक्षतपुष्पचरोचितदीपधूपफलनाय धरे अर्घ्यपणा भक्त धरणेन्द्र भार्ये पद्मावती महादेवे अर्घ्यं समर्पयामि स्वाहा इन्द्राग्निदण्डधरणैरुत्यपाशपाणि वायुत्तरेण शशिमौलिपनीन्द्रचन्द्रा युवमिह सानुचरासचिन्ना स्वं सम्प्रति चतबलिं जिनपाभिषेके ॐ मां क्रों म्रीं इन्द्र आगच्छ इन्द्राय स्वाहा ॐ मां क्रों म्रीं आग्ने आगच्छ आग्ने स्वाहा मां क्रों म्रीं यम आगच्छ यमाय स्वाहा ॐ मां क्रों म्रीं नैऋत्य आगच्छ नैरुत्याय स्वाहा ॐ मां क्रों म्रीं वरुणागच्छ वरुणाय स्वाहा ॐ मां क्रों म्रीं पवन आगच्छ पवनाय स्वाहा ॐ मां क्रों म्रीं कुबेरागच्छ कुबेराय स्वाहा ॐ मां क्रोमृं ईशान आगच्छ ईशानाय स्वाहा ॐ मां धरणेन्द्र आगच्छ धरणेन्द्राय स्वाहा ॐ मां क्रों म्रीं सोम आगच्छ सोमाय स्वाहा ॐ इन्द्रादि दष्टिक्पालकेभ्यो इदम् अर्घ्यं पाद्यं दन्दम् अक्षतं पुष्पं चरुं दीपं धूपं फलं स्वस्तिकं यज्ञभागं च यजामहे प्रतिघृहतां प्रतिघृहतामिति स्वाहा श्रीशारदासुमुखनिर्गतबीजवर्ण श्रीमाङ्गलिकवरसर्वजनस्य नित्यम् श्रीमत्स्वयं क्षपति तस्य विनाश विघ्नं श्रीखारवर्णलिखितं जिनभद्रपीठे श्री अर्हं श्रीलेखनं करोमि स्वाहा ॐ प्रीं श्रीपूजनं करोमि स्वाहा यं पाण्डुकामलशिला गतमादिदेव मस्नापय सुरवराम् शैलमूर्तिं कल्याणमिस्तुरहमक्षततोयपुष्पे सम्भावयामि पुर एव तदीय बिम्बम् ॐ श्रीं क्लीं ऐमर्हं श्री धर्मतीर्थादिनाथ भगवन् इह पाण्डुकशिलापीठे तिष्ठ तिष्ठ इति स्वाहा जगतः सर्वशान्तिं करोतु पुण्याहमद्य समुहान्ति च मङ्गलानि सर्वे प्रष्टमनसज्ज भवन्तु भव्या पुण्योदकेन भगवन्तमन ज्ज्वलतनुं परिवर्तयामि ॐ श्री जिनेन्द्रस्य पुण्योदकेन अवतरणं करोमि ओ मोऽर्हते भगवते श्रीमते पवित्रतरजलेन श्रीपादप्रक्षालनं करोमि स्वाहा जन्मोत्सवादिसमयेषु यदीयकीर्ति कीर्ति सेन्द्रासुराप्रमदभा तस्याग्रतो जिनपते परया विशुद्ध्या पुष्पाञ्जलिमलयजात्रमुपाक्षितोपेम् ॐ ह्रीं श्री जिनपते पुष्पाञ्जलिं क्षिपेत। हस्तद्वयाग्रकलितामलता न चूट कोटिस्थितेन शुभदर्शनेन निर्दग्धकर्मरजसो जिननायकस्य नीराजनं झटिति दूरतकीव कुर्वे समस्त निरञ्जनद्रव्ये निरञ्जनं करोमि स्वाहा नातत्रिलोकमहिताय दशप्रकार धर्माम्बुदृष्टिपरिषिक्तजगत्रया अर्घ्यं महार्घ्यगुणरत्नमहार्णवाय तुभ्यं ददामि कुसुमै विशदाक्षतेश्चे ॐ मृ त्रैलोक्यमयिताय जिनेश्वराय अर्घ्यं निरुपामिति स्वाहा सत्पल्लवार्जितमुखान् कलदोत्तरूप्य, ताम्रारकूटघटितान् पयसा सुपूर्णान् वियगतान्, चतुरस्रमोद्रान् संस्थापयामि कलशाञ्चिनमेदिकान्ते ॐ स्वस्ते कलशस्थापनं करोमि स्वाहा ॐ रं रीं रौं नीं रैं रौं नेत्रायसं कलशार्चनं करोमि स्वाहा कलशेषु स्थापितेषु सोदकानि गन्धानि अक्षतानि पुष्पाणि हिरण्यानि च निक्षेपये श्रीगुरवावली श्रेयपद्मविकासवासरमणि शाद्वादरक्षामणि संसारोरगदर्पगारुणमणि भव्योगचिन्तामणि आश्रान्ताक्षय श्रीमन्तमुक्तामणि श्रीमतेव शिरोमणि विजयते श्रीपार्श्वनाथोजिनः आहाराभयवैषज्यशास्त्रदानदत्तावदानानां खण्डस्फुटितजीर्णनूतन चैत्यचैत्यालयोद्धारणैक धीराणां यात्राप्रासाद प्रतिष्ठितावि सप्तक्षेत्र धनवितरणैकशीला तर्कव्याकरण छन्दालङ्कार साहित्यकाव्यकाभिधान निमित्तशास्त्रसिद्धान्तमहापुरुणादि शास्त्रसरोजर शास्त्र स्वास्वादन मदोत्कट मधुकरायमाणां निजकुल कमलविकासनैकमार्दण्डानाम् आश्रितश्रीजिनकल्परक्षः श्रीजिन गन्धोदकेन पवित्रीकृतोत्तमाङ्ग शुद्ध सम्यक्त्वादि द्वादशरत्नाकर सङ्गभारधुरन्धरः राजसभाङ्गार सार सदा प्रतिपालक इत्यादि अनेक अनेकगुणागणालङ्कृतानां नगरे श्रीपार्श्वनाथतीर्थङ्कर पदकमलाराधाका गणाधिपति गणधराचार्य श्री कुन्तु सागरजी गुरुदेव संघश्च प्रज्ञाश्रमण सारस्वताचार्य श्री देवनन्दी गुरुदेव संघस्य परं पूज्य ध्यानदिवाकर मुनिप्रवर अनुष्ठानविशेषज्ञविशिष्टरामकथाकार श्री श्री श्रीजयकीर्तिगुरुदेवसङ्गस्य मंगलार्थम, पुण्यार्थं मङ्गलार्थं तुष्टिपुष्ट्यार्थम् आरोग्यैश्वर्यसमृद्ध्यर्थं भव्यजनै णे सृज्नेश्वराभिषेके सावधाना भवतु सर्वे जनाः